नमो भगवते वासुदेवाय। श्रीशुक उवाच तस्यासन् विश्वरूपस्य शिरांसि त्रीणि भारत सोमपीठं सुरापीठमन्नादमिति शुश्रुम स वै बर्हिषि देवेभ्यो भागं प्रत्यक्षमुच्चकैः अवदद्यस्य पितरो देवाः सप्रश्रयन् नृप स एव हि ददौ भागं परोक्षमसुरान् प्रति यजमानो वहद्भागं मातृस्नेहवशानुगः तद्देवहेलनन्दस्य धर्मालीकं सुरेश्वरः आलक्ष्य तरसा भीतस्तच्चीर्षाण्यच्छिनदृशा सोमपीठन्तु यत्तस्य शिर आसीत् कपिञ्जलः कलविङ्कः सुरापीठमन्नादं यत्सतित्तिरिः ब्रह्महत्यामञ्जलिना जग्राह यदपीश्वरः संवत्सरान्ते तदघं भूतानां सविशुद्धये भूम्यम्बुद्रुमयोषिद्भ्यश्चतुर्धा व्यभजद्धरिः भूमिस्तुरीयञ्जग्राहखातपूरवरेण वै ईरिणं ब्रह्महत्याया रूपं भूमौ प्रदृश्यते तुर्यञ्छेदविरोहेण वरेण जगृहुर्द्रुमाः तेषान्निर्यासरूपेण ब्रह्महत्या प्रदृश्यते शश्वत्कामवरेणाहं स्तुरीयं जगृहुस्त्रियः रजोरूपेण तास्वं होमासि मासि प्रदृश्यते द्रव्यभूयो वरेणापस्तुरीयं जगृहुर्मलं तासु बुद्बुदफेनाभ्यां दृष्टं तद्धरति क्षिपन् हतपुत्रस्ततस्त्वष्टा जुहावेन्द्राय शत्रवे इन्द्रशत्रो विवर्धस्वमाचिरञ्जहि विद्विषम् अथान्वाहार्यवचनादुत्थितो घोरदर्शनः कृतान्त इव लोकानां युगान्तसमये यथा विश्वग्विवर्धमानन्तमिषु मात्रं दिने दिने दग्धशैलप्रतीकाशं सन्ध्याभ्रानीकवर्चसं तप्तताम्रशिखाश्मश्रुं मध्याह्नार्कोग्रलोचनं देदीप्यमाने त्रिशिखे शूल आरोप्य रोदसी नृत्यन्तमुन्नदन्तं च चालयन्तं पदामहीं दरीगम्भीरवक्त्रेण पिबता च नभस्थलं लिखता जिह्वयर्क्षाणि ग्रसता भुवनत्रयम् महता रौद्रदंष्ट्रेण जृम्भमाणं मुहुर्मुहुः वित्रस्तादुद्रुवुर्लोकावीक्ष्य सर्वे दिशो दश येनावृता इमे लोकास्तमसा त्वाष्ट्रमूर्तिना स वै वृत्रजिति प्रोक्तः पापः परमदारुणः तन्निजघ्नुरभिद्रुत्य सगणा विबुधर्षभाः स्वैर्दिव्यास्त्रशस्त्रौघैः सोऽग्रसत्तानि कृत्स्नशः ततस्ते विस्मिताः सर्वे विषण्णाग्रस्ततेजसः प्रत्यञ्चमादिपुरुषमुपतस्थुः समाहिताः देवा ऊचुः वायुवम्बराज्ञप्क्षितयस्त्रिलोका ब्रह्मादयो ये वयमुद्विजन्तः हरामयस्मै बलिमन्तकोऽसौ बिभेति यस्मादरणं ततो नः अविस्मितन्तं परिपूर्णकामं स्वेनैव लाभेन समं प्रशान्तं विनोपसर्पत्यपरं हि बालिशश्वलाङ्गुलेनातितितर्ति सिन्धुम् यस्योरुशृङ्गे जगतीं स्वनावं मनुर्यथा बध्यततारदुर्गम्
स एव नस्त्वाष्ट्रभयाद्दुरन्तात्राताश्रितान् वारिचरोऽपि नूनम् पुरा स्वयंभूरपि संयमाम्भस्युदीर्णवातोर्मिरवैः कराले एको रविन्दात्पतितस्ततार तस्माद्भयाद्येन स नोऽस्तु पारः य एक ईशो निजमायया नः ससर्जयेनानुसृजाम विश्वम् वयन्न यस्यापि पुरः समीहतः पश्याम लिङ्गम् पृथगीशमानिनः यो नः स्वपत्नैर्भृशमर्द्यमानान् देवर्षितिर्यङ्घ्रिषु नित्यजेव कृतावतारस्तनुभिः स्वमायया कृत्वात्मसात् पाति युगे युगे च तमेव देवं वयमात्मदैवतं परं प्रधानं पुरुषं विश्वमन्यं व्रजाम सर्वे शरणं शरण्यं स्वानां स नो धास्यति शं महात्मा। श्रीशुक उवाच इति तेषां महाराजसुराणामुपतिष्ठताम् प्रतीच्यान्दिश्य भूदाविशङ्खचक्रगदाधरः आत्मतुल्यैः षोडशभिर्विना श्रीवत्सकौस्तुभौ पर्युपासितमुन्निद्रशरदम्बुरुहे क्षणम् दृष्ट्वा तमवनौ सर्व ईक्षणाह्लादविक्लवाः दण्डवत्पतिता राजञ्छनैरुत्थाय तुष्टुवुः देवा ऊचुः नमस्ते यज्ञवीर्याय वयसे उत ते नमः नमस्ते ह्यस्तचक्राय नमः सुपुरुहूतये यत्ते गतीनां तिसृणामीशितुः परमं पदम् नार्वाचीनो विसर्गस्य धातर्वेदितुमर्हति ॐ नमस्तेऽस्तु भगवन्नारायण वासुदेवादिपुरुषमहापुरुषमहानुभाव परममङ्गल परमकल्याण परमकारुणिक केवल जगदाधार लोकैकनाथ सर्वेश्वर लक्ष्मीनाथ परमहंस परिव्राजकैः परमेणात्मयोगसमाधिना परिभावित परिस्फुट पारमहंस्य धर्मेणोद्घाटिततमः कपाटद्वारे चित्ते वावृत आत्मलोके स्वयमुपलब्ध निजसुखानुभवो महान् दुरवबोध इव तवायं विहारयोगो यदशरणो शरीर इदमनवेक्षितास्मत्समवाय आत्मनैवाविक्रियमाणेन सगुणमगुणसृजसि पासि हरसि अध तत्र भवान् किं देवदत्तवदिह गुणविसर्गपतितः पारतन्त्रेण स्वकृतकुशलाकुशलं फलमुपाददात्याहोस्विदात्मा राम उपशमशीलः समञ्जसदर्शनबुधास्त इति भावनविदामः न हि विरोध उभयं भगवत्यपरिगणितगुणगणे ईश्वरेण वगाह्यमाहात्म्यैर्वाचीन विकल्पवितर्कविचारप्रमाणाभासकुतर्कशास्त्रकलिलान्तःकरणाश्रय दुरवग्रहवादिनाम् विवादानवसर उपरत समस्तमायामये केवल एवात्ममायामन्तर्धाय कोऽन्वर्थो दुर्घट इव भवति स्वरूपद्वयाभावात् समविषममतीनां मतमनुसरसि यथा रज्जुखण्डः सर्पादिधियाम् त एव हि पुनः सर्ववस्तुनि वस्तुस्वरूपः सर्वेश्वरः सकलजगत्कारणकारणभूतः सर्वप्रत्यगात्मत्वात् सर्वगुणाभासोपलक्षितजेकजेव पर्यवशेषितः अथः वावतव महिमामृतरससमुद्रविप्रुषा सकृदवलीढया स्वमनसि निष्यन्दमानानवरतसुखेन विस्मारितदृष्टश्रुतविषयसुखलेशाभासाः परमभागवता एकान्तिनो भगवति सर्वभूतप्रियसुहृदि सर्वात्मनि नितरां निरन्तरं निर्वृतमनसः कथमुह वा एते मधुमथन पुनः
स्वार्थकुशला ह्यात्मप्रियसुहृदः साधवस्त्वच्चरणाम्बुजानुसेवां विसृजन्ति न यत्र पुनरयं संसारपर्यावर्तः। त्रिभुवनात्मभवन त्रिविक्रम त्रिनयन त्रिलोकमनोहरानुभाव तवैव विभूतयोदितिजदनुजातयश्चापि तेषामनुपक्रमसमयोऽयमिति स्वात्ममायया सुरनरमृगमिश्रितजलचराकृतिभिर्यथापराधं दण्डं दण्डधरदधर्थजेवमेनमभि भगवञ्जहित्वाष्ट्रमुतयति मन्यसे। अस्माकन्ताभकानां तव नतानां तततामह तव चरणनलिनयुगलध्यानानुबद्धहृदयनिगडानां स्वलिङ्गविवरेणात्मसात्कृतानाम् अनुकम्पानुरञ्जितविशदरुचिरशिशिरस्मितावलोकेन विगलितमधुरमुखरसामृतकलया चान्तस्तापमनघार्हसि शमयितुम्। अथ भगवंस्तवास्माभिरखिलजगदुत्पत्तिस्थितिलयनिमित्तायमानदिव्यमाया विनोदस्य सकलजीवनिकायानामन्तर्हृदयेषु बहिरपि च ब्रह्म प्रत्यगात्मस्वरूपेण प्रधानरूपेण च यथा देशकालदेहावस्थानविशेषं तदुपादानोपलम्भकतयानुभवतः सर्वप्रत्ययसाक्षिण आकाशशरीरस्य साक्षात् परब्रह्मणः परमात्मनः कियानिह वार्थविशेषो विज्ञापनीयः स्यात् विस्फुलिङ्गादिभिरिव हिरण्यरेतसः। अत एव स्वयं तदुपकल्पयास्माकं भगवतः परमगुरोस्तव चरणशतपलाशच्छायां विविधवृजिनसंसारपरिश्रमोपशमनीमुपसृतानां वयं यत्कामेनोपसादिताः। अथो ईशजहित्वाष्ट्रं ग्रसन्तं भुवनत्रयं ग्रस्तानि येन नः कृष्णतेजांस्यस्त्रायुधानि च हंसाय दह्रनिलयाय निरीक्षकाय कृष्णाय मृष्टयशसे निरुपक्रमाय सत्सङ्ग्रहाय भवपान्थनिजाश्रमाप्तावन्ते परीष्टगतये हरये नमस्ते। श्रीशुक उवाच अथैव मीडितो राजन् सादरं त्रिदशैर्हरिः स्वमुपस्थानमाकर्ण्य प्राहतानभिनन्दितः। श्रीभगवानुवाच प्रीतोऽहं वः सुरश्रेष्ठा मदुपस्थानविद्यया आत्मैश्वर्यस्मृतिः पुंसां भक्तिश्चैव यया मयि किन्दुरापं मयि प्रीते तथापि विबुधर्षभाः मय्येकान्तमतिर्नान्यन्मत्तो वाञ्छति तत्त्ववित् न वेदकृपणश्रेय आत्मनो गुणवस्तुदृक् तस्य तानिच्छतो यच्छेद्यदि सोऽपि तथाविधः स्वयं निःश्रेयसं विद्वान्न वक्त्यज्ञाय कर्म हि नरातिरोगिणोपथ्यं वाञ्छतो हि भिषक्तमः मघवन्यातभद्रं वो दध्यं च मृषिसत्तमम् विद्याव्रततपःसारङ्गात्रं याचतमाचिरम् स वा अधिगतो दध्यङ्गश्विभ्यां ब्रह्मनिष्कलम् यद्वा अश्वशिरो नाम तयोरमरतां व्यधात् दध्यङ्गाथर्वणस्त्वष्ट्रे वर्माभेद्यं मदात्मकम् विश्वरूपाय यत्प्रादात्त्वष्टाय त्वमधास्ततः युष्मभ्यं याचितोऽश्विभ्यां धर्मज्ञोऽङ्गानि दास्यति ततस्तैरायुधश्रेष्ठो विश्वकर्मविनिर्मितः येन वृत्रशिरो हर्ता मत्तेज उपबृंहितः तस्मिन् विनिहते यूयं तेजोऽस्त्रायुधसम्पदः भूयः प्राप्स्यथ भद्रं वो न हिंसन्ति च मत्परान्
इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नवमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनम्। गोविन्द गोविन्द।